विश्वजित कर्ता विश्वात्मा विश्वतो मुखः विश्वेश्वरो विश्वयो निर्नियतात्मा जितेन्द्रियः कालाशयः कालकर्ता कालः कालनाशनः महायोगी महासिद्धिर्महात्मा सुमहाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भावितात्मा भूतान्तःकरणं शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः प्राप्तयानः परप्राणः भूतात्मा प्रयतः प्रियः नयः सहस्रपात् साधुर्दिव्यकुण्डलमण्डितः अव्यङ्गधारी धीरात्मा सविता वायुवाहनः समाहितमतिर्दाता विधाता कृतमङ्गलः कपर्दी कल्पपाद रुद्रः सुमना धर्मवत्सलः समायुक्तो विमुक्तात्मा कृतात्मा कृतिनां वरः अविचिन्त्य वपुः श्रेष्ठो महायोगी महेश्वरः कान्तः कामारिरादित्यो नियतात्मा निराकुलः कामः कारुणिकः कर्ता कमलाकरबोधनः सप्त सप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः सञ्जीवनो जीवनाथो जयो जीवो जगत्पतिः अयुक्तो विश्वनिलयः संविभागी वृषध्वजः वृषाकपिः कल्पकर्ता कल्पान्तःकरणो रविः एकचक्ररथो मौनी सुरथो रथिनां वरः सक्रोधनो रश्मिमाली तेजो राशिर्विभावसुः दिव्यकृद्दिनकृद्देवो देवदेवो दिवस्पतिः दीननाथो हरो होता दिव्यबाहुर्दिवाकरः यज्ञो यद्यपतिः पूषा स्वर्णरेताः परावरः परापरज्ञस्तरणी रंशुमाली मनोहरः प्राज्ञः प्राज्ञपतिः सूर्यः सविता विष्णुरंशुमान् सदा गतिर्गन्धवहो विहितो विधिराशुगः पतङ्गः पतगस्थानुर्विहङ्गो विहगोवरः हर्यश्वो हरिताश्वश्च हरिदश्वो जगत्प्रियः त्र्यम्बकः सर्वदमनो भावितात्माभिषग्वरः आलोककृल्लोकनाथो लोकालोकनमस्कृतः कालः कल्पान्तको वह्निस्तपनः सम्प्रतापनः विरोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्ररश्मिर्मिहिरो विविधाम्बरभूषणः खगप्रतर्दनो धन्यो हयगो वाग्विशारदः श्रीमानशिशिरो वाग्मी श्रीपतिः श्रीनिकेतनः श्रीकण्ठः श्रीधरः श्रीमान् श्रीनिवासो वसुप्रदः कामचारी महामायो महोग्रो विदितामयः तीर्थक्रियावान् सुनयो विभक्तो भक्तवत्सलः कीर्तिः कीर्तिकरो नित्यः कुण्डली कवचीरथी हिरण्यरेता सप्ताश्वः प्रयतात्मा परन्तपः बुद्धिमानमरश्रेष्ठो रोचिष्णुः पाकशासनः समुद्रोधनदोधाता मान्धाता कश्मलापः तमुग्नो ध्वान्तः वह्निर्होतान्तः करुणो गुहः पशुमान् प्रयतानन्दो भूतेशः श्रीमताम्बरः नित्योदितो नित्यरथः सुरेशः सुरपूजितः अजितो विजितो जेता जङ्गमस्थावरात्मकः जीवानन्दो नित्यगामी विजेता विजयप्रदः पर्जन्योऽग्निस्थितिस्थेयस्थविरोत्थ निरञ्जनः प्रद्योतनोरथारूढः सर्वलोकप्रकाशकः ध्रुवो मेषी महावीर्यो हंसः संसारतारकः सृष्टिकर्ता क्रियाहेतुर्मार्तण्डो मरुताम्पतिः मरुत्वान्दहनस्त्वष्टा भगो भर्गोर्यमाकपिः वरुणेशो जगन्नाथ कृतकृत्यः सुलोचनः विवस्वान् भानुमान् कार्यकारणस्तेजसां निधिः असङ्गगामी तिग्मांशुर्घर्मांशुर्दीप्तिदीधितिः सहस्रदीधितिर्ब्रध्नः सहस्रांशुर्दिवाकरः गभस्तिमान् दीधितिमान् स्रग्वी मणिकुलद्युतिः भास्करः सुरकार्यज्ञः सर्वज्ञस्तीक्ष्णदीधितिः सुरज्येष्ठः सुरपतिर्बहुज्ञो वचसाम्पतिः तेजो निधिर्बृहत्तेजा बृहत्कीर्तिर्बृहस्पतिः अहिमानूर्जितो धीमानामुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर्धनेशो गणनायकः तीव्रप्रतापनस्तापी तापनो विश्वतापनः
कार्तस्वरो ऋषिकेश पद्मानन्दोति नन्दितः पद्मनाभो मृताहार स्थितिमान् केतुमान्नभः अनाद्यन्तोऽच्युतो विश्वो विश्वामित्रो घृणिर्विराट् आमुक्तकवचो वाग्मी कञ्चुकी विश्वभावनः अनिमित्तगतिश्रेष्ठ शरण्यः सर्वतोमुखः विगाही वेणुरसः समायुक्तः समाक्रतुः धर्मकेतुर्धर्मरतिः संहर्ता संयमो यमः प्रणतार्तिहरो वायुः सिद्धकार्यो जनेश्वरः नभो विगाहनः सत्यः सवितात्मा मनोहरः हारी हरिर्हरो वायुर्ऋतुः कालानलद्युतिः सुखसेव्यो महातेजा जगतामेककारणम् महेन्द्रो विष्णुतस्तोत्रम् स्तुतिहेतुः प्रभाकरः सहस्रकर आयुष्मान् अरोषः सुखदः सुखी व्याधिः सुखदः सौख्यम् कल्याणः कलताम्बरः आरोग्यकारणम् सिद्धिर्वृद्धिर्बृहस्पतिः हिरण्यरीता आरोग्यम् विद्वान् ब्रह्मो बुधो महान् प्राणवान् धृतिमान् घर्मो घर्मकर्ता रुचिप्रदः सर्वप्रियः सर्वसः सर्वशत्रु विनाशनः प्रांशुर्विद्योतनो द्योतः सहस्रकिरणकृतिः केयूरी भूषणोद्भासी भासितो भासनो नलः शरण्यातिहरो होता खद्योतः खगसत्तमः सर्वद्योतो भवद्योतः सर्वद्युतिकरो मतः कल्याणः कल्याणकरः कल्यः कल्यकरः कविः कल्याणकृत्कल्यवपुः सर्वकल्याणभाजनम् शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मा सुनयः सुवर्चावर्चसोज्ज्वलः वर्चस्वी वर्चसामीशस्त्रैलोक्येषो वशानुगः तेजस्वी सुयशावर्ष्मी वर्णाध्यक्षो बलिप्रियः यशस्वी तेजोनिलयस्तेजस्वी प्रकृतिस्थितः आकाशगः शीघ्रगतिराशुगो गतिमान् खगः गोपतिर्ग्रह देवेशो गोमानेक प्रभञ्जनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योग नित्यो नभस्वान सुरान्तकः रक्षोघ्नो विघ्नशमनः किरीटी सुमनः प्रियः मरीचिमाली सुमति कृताभिख्य विशेषकः शिष्टाचारः शुभाकारः स्वचाराचार तत्परः मन्दारो माठरो वेणुः क्षुधा पक्ष्मापतिर्गुरुः सुविशिष्टो विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेतः प्रियो ज्ञेयः सामगो मोक्षदायकः सर्ववेद प्रगीतात्मा सर्ववेदलयो महान् वेदमूर्तिश्चतुर्वेदो वेदभृद्वेदपारगः क्रियावानसितो जिष्णुर्वरीयांशुर्वरप्रदः व्रतचारी व्रतधरो लोकबन्धुरलङ्कृतः अलङ्काराक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो भूष्णुर्भुवनपूजितः चक्रपाणिर्ध्वजधरः सुरेशो लोकवत्सलः वाग्मीपतिर्महाबाहु प्रकृतिर्विकृतिर्गुणः अन्धकारापः श्रेष्ठो युगावर्तो युगादिकृत् अप्रमेयः सदा योगी निरहङ्कार ईश्वरः शुभप्रदः शुभः शास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चैर्नकारो वृद्धिदो नलः बलभृद्बलदो बन्धुर्मतिमान् बलिनां वरः अनङ्गो नागराजेन्द्रः पद्मयो निर्गणेश्वरः संवत्सरः ऋतुर्नेता कालचक्रप्रवर्तकः पद्मीक्षणः पद्मयोनिः प्रभावानमरः प्रभुः सुमूर्ति सुमति सोमो गोविन्दो जगदादिजः पीतवासा कृष्णवासा दिग्वासास्त्विन्द्रियातिगः अतीन्द्रियोऽनेकरूपः स्कन्दः परपुरञ्जयः शक्तिमान् जलदृग्भास्वान् मोक्षहेतुरयो निजः सर्वदर्शी जितादर्शो दुःस्वप्नाशुभनाशनः माङ्गल्यकर्ता तरणीर्वेग्वान् कष्मलापः स्पष्टाक्षरो महामन्त्रो विशाखो यजनप्रियः विश्वकर्मा महाशक्तिर्द्युतिरीशो विहङ्गमः विचक्षणो दक्ष इन्द्रः प्रत्यूषप्रियदर्शनः
अखिन्नो वेद निलयो वेद विद्विदिताशयः प्रभाकरोजितरिपुः सुजनो ऋणसारथिः कुनाशी सुरतस्कन्दो महितोऽभिमतो गुरुः ग्रहराजो ग्रहपतिर्ग्रहनक्षत्रमण्डलः भास्करः सततानन्दो नन्दनो नरवाहनः मङ्गलोऽथ मङ्गलवान् माङ्गल्यो मङ्गलावहः मङ्गल्यचारुचरितशीर्णः सर्वव्रतो व्रती चतुर्मुखः पद्ममाली पूतात्मा प्रणतार्तिहा अकिञ्चनः सतामीशो निर्गुणो गुणवाञ्चुचिः सम्पूर्णः पुण्डरीकाक्षो विधेयो योगतत्परः सहस्रांशु क्रतुमति सर्वज्ञः सुमति सुवाक् सुवाहनो माल्यदामा कृताहारो हरिप्रियः ब्रह्मा प्रचेता प्रथितः प्रयतात्मा स्थिरात्मकः शतबिन्दुः शतमुखो गरीयाननलप्रभः धीरो महत्तरो विप्रः पुराणः पुरुषोत्तमः विद्याराजाधिराजो हि विद्यावान् भूतिदस्थितः अनिर्देश्य वपुः श्रीमान् विपाप्मा बहुमङ्गलः स्वस्थितः सुरथः स्वर्णो मोक्षदो बलिकेतनः निर्द्वन्द्वो द्वन्द्वः सर्गः सवर्गः सम्प्रकाशकः दयालु सूक्ष्मधीक्षान्ति क्षेमस्थितिप्रियः भूधरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचनः महावराह प्रियकृद्दाता भोक्ता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णोऽथ महेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधाशनः विचित्ररथ एकाकी सप्तसप्तिः परात्परः सर्वोददिस्थितिकरस्थितिस्थेयस्थितिप्रियः निष्कलः पुष्कलो विभुर्वसुमान्वासवप्रियः पशुमान्वासवस्वामी वसुधामा वसुप्रदः बलवान् ज्ञानवांस्तत्त्वम् ओङ्कारस्त्रिषु संस्थितः सङ्कल्पयोनिर्दिनकृद् भगवान् कारणापहः नीलकण्ठो धनाध्यक्षश्चतुर्वेदप्रियं वदः वषट्कारोद्गात होता स्वाहाकारो हुताहुतिः जनार्दनो जनानन्दो नरो नारायणोऽम्बुदः सन्देहनाशनो वायुर्धन्वी सुरनमस्कृतः विग्रही विमलो विन्दुर्विशोको विमलद्युतिः द्युतिमान् द्योतनो विद्युद्विद्यावान् विदितो बली घर्मदो हिमदोहासः कृष्णवर्त्मा सुताजितः सावित्री भावितो राजा विश्वामित्रो घृणिर्विराट् सप्तार्चिः सप्ततुरगः सप्तलोक नमस्कृतः सम्पूर्णोऽथ जगन्नाथः सुमनाशोभनप्रियः सर्वात्मा सर्वकृत्सृष्टिः सप्तिमान् सप्तमी प्रियः सुमेधा मेधिको मेध्यो मेधावी मधुसूदनः अङ्गिरः पतिः कालज्ञो धूमकेतुः सुकेतनः सुखी सुखप्रदः सौख्यम् कामी कान्तिप्रियो मुनिः सन्तापनः सन्तपन आतपस्तपसाम्पतिः उमापतिः सहस्रांशुः प्रियकारी प्रियङ्करः प्रीतिर्विमन्युरम्भोऽथ खञ्जनो जगताम्पतिः जगत्पिता प्रीतमनः सर्वखर्वो गुहोचलः सर्वगो जगदानन्दो जगन्नेता सुरारिहा श्रेयः श्रेयस्करो ज्यायान्महानुत्तम उद्भवः उत्तमो मेरुमेयोऽथद्धरणो धरणीधरः धराध्यक्षो धर्मराजो धर्माधर्मप्रवर्तकः रथाध्यक्षो रथगतिस्तरुणस्तनितो नलः उत्तरोऽनुत्तरस्तापी अवाक्पतिरपाम्पतिः पुण्यसङ्कीर्तनः पुण्यो हेतुर्लोकत्रयाश्रयः स्वर्भानुर्विगतानन्दो विशिष्टोत्कृष्टकर्मकृत् व्याधिप्रणाशनक्षेमः शूरः सर्वजिताम्बरः एकरथो रथाधीशः पिता शनैश्चरस्य हि वैवस्वत गुरुर्मृत्युर्धर्मनित्यो महाव्रतः प्रलम्बहारा सञ्चारी प्रद्योतो द्योतितानलः सन्तापहृत्परो मन्त्रो मन्त्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रियः शम्भुर्मरुतामीश्वरेश्वरः संसारगतिविच्चेत्ता संसारार्णवतारकः
सप्तजिह्वसहस्राची रत्नगर्भोपराजितः धर्मकेतुरमेयात्मा धर्माधर्मवरप्रदः लोकसाक्षी लोकगुरुर्लोकेशश्चण्डवाहनः धर्मयूपो यूपवृक्षो धनुष्पाणिर्धनुर्धरः पिनाकद्रुन्महोत्साहो महामायो महाशनः वीरशक्तिमतां श्रेष्ठः सर्वशस्त्रभृतांवरः ज्ञानगम्यो दुराराध्यो लोहिताङ्गो विवर्धनः खगोन्धो धर्मदो नित्यो धर्मकृच्चित्रविक्रमः भगवानात्मवान् मन्त्रस्त्यक्षरो नीललोहितः एकोनेकस्त्रयी कालः सविता समितिञ्जयः शाङ्गधन्वानलो भीमः सर्वप्रहरणायुधः सुकर्मा परमेष्ठी च नाकपाली दिविस्थितः वदान्यो वासुकिर्वैद्य आत्रेयोऽथ पराक्रमः द्वापरः परमोदारः परमो ब्रह्मचर्यवान् उदीच्य वेषो मुकुटी पद्महस्तो हिमांशुभृत् सितः प्रसन्न वदनः पद्मोदरनिभाननः सायं दिवा दिव्यवपुरनिर्देश्यो महालयः महारथो महानीशः शेषः सत्त्वरजस्तमः धृतातपत्र प्रतिमो विमर्षी निर्णयस्थितः अहिंसकः शुद्धमतिरद्वितीयो विवर्धनः सर्वतो धनदो मोक्षो विहारी बहुदायकः चारुरात्रिहरो नाथो भगवान् सर्वगोव्ययः मनोहरवपुःशुभ्रशोभनः सुप्रभावनः सुप्रभावः सुप्रतापः सुनेत्रो दिग्विदिक्पतिः राज्ञी प्रियः शब्दकरो ग्रहेशस्तिमिरापहः संहीकेयरिपुर्देवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वरपतिस्तथा अनादिरूपो दितिजो रत्नकान्तिप्रभामयः जगत्प्रदीपो विस्तीर्णो महाविस्तीर्णमण्डलः एकचक्ररथस्वर्णरथस्वर्णशरीरदृक् नीरालम्बो गगनगो धर्मकर्मप्रभावकृत् धर्मात्मा कर्मणां साक्षी प्रत्यक्षः परमेश्वरः मेरुसेवी सुमेधावी मेरुरक्षाकरो महान् आधारभूतो रतिमांस्तथा च धनधान्यकृत् पापसन्तापहर्ता च मनोवाञ्छितदायकः रोगहर्ता राज्यदायी रमणीयगुणोन्नृणी कालत्रयानन्तरूपो मुनिवृन्दनमस्कृतः सन्ध्यारागकरः सिद्धः सन्ध्यावन्दनवन्दितः साम्राज्यदाननिरतः समाराधनतोषवान् भक्तदुःखक्षयकरो भवसागरतारकः भयापहर्ता भगवान् अप्रमेयः पराक्रमः मनुस्वामी मनुपतिर्मान्यो मन्वन्तराधिपः